भवन्तु ते मङ्गल। ओं हरि ओं मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदन मङ्गलं पुण्डरीकाक्षो मङ्गलं गरुडध्वजः माधवो माधव विष्णु माधवो माधवो हरिः स्मरन्ति साधवा नित्य सर्वकार्येषु माधवः। ओं आपयिष्टामय भूवतान ऊर्जे दधातन महिरणाय चक्षुषे जुगसीवो तमोरस तस्य भाजयते हनौ स त्रिव मातर तस्मारङ्गमावजस्य खेयाजिन्यथ आपो जनथाचलः। भरद्वाज गोत्रेण श्रीमदा गौराङ्गचन्द्र दासेन मया मम विष्टसिद्धेन विना ब्रह्मवटुग्रहणे विनियोगः। मोङ्गतसि कुसुमश्याम पद्माख्य पितवासस कदम्ब मालिन कृष्ण ध्यायतङ्गनास्ति दुर्गति। योंग चन्दनस्य महापुण्य पवित्रो पापनाशन आपदङ्ग हरित नित्य लक्ष्मीनिवासतु सर्वदा। गन्धद्वारं दुराधर्षं नित्य कृष्णां करिष्ये ईश्वरी ईश्वरे सर्वभूतानां त्वामेवोपभये श्रिय। ओं प्रणवे प्रयत्रयं प्रमुखमूलमन्त्रतः तिल तण्डुल पुष्पाणि तुलसी दलमुद्विकेत् सुधर्व चन्दनमपेतं ताम्रपत्र सुशोभित पूर्वाभिमुखामवश्य संकल्पमाचरित बुद्धपकै नमस्कार कर। ओं अभिस्मृत्यर्थसिद्ध्यर्थं पूजोति जो सुरासुरै सर्वविघ्न विनाशाय गणाधिपतये नमः। बाँते प्राणतो गुणा। ओं विष्णु गङ्गे च यमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले अस्मिन् सन्निधिं भव। कुरुक्षेत्र गया गङ्गा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि विनायकादि पूजार्चन दलयात्रा संकल्प काले भवन्ति। गङ्गाद्या सरितमवह्यां यत्र गच्छं विष्णु शुक्लाम्बरधर विष्णु हसिवर्णं चतुर्भुजं प्रसन्न वदनं ध्याय सर्वविघ्न प्रशान्तये मृते सकल कल्याणं भाजनं यत्र जायते पुरुषं तम जगनित्य वज्रामि शरणं हरि शङ्खचक्र गदापाणि ज्वरकान्वेच्युत गोविन्दं पुण्डरीकाक्षो रक्षामं शरणागतं विष्णु अद्येह पुण्यहानि विशिष्ट भारत भूप्रदेशे महामङ्गलकटकप्रद तमे भाद्रव मासे शुक्लपक्षे अद्य चतुर्थायं तिथौ भौमवासरे सतीनामधेयनक्षेत्रे तुलाराशि श्रीभास्करे कन्या राशि चन्द्रमस्य एवं स्थानावस्थितेषु भौमादिग्रह योग लग्न करण मुहूर्त कंसकेषु एवं पूर्वगत विधि विश्रणाविष्टाय शुभंग पुण्यस्थो काश्यपादि नानागोत्र नाना सकाशायिक दशधायैव तथा समस्त दाता भक्ता उद्योगता सोऽसजनानं तथा च ग्रामवासी जनानं प्रतिनिधिभूतहं यजमानस मनविष्ट पुण्यार्थे परिवार मनमंसित फलप्राप्तिपूर्वक धर्म अर्थ काम मुख्य चतुर्वर्ग फलप्रत्यार्थ आध्यात्मिक आदि दैविक आदि भवनार्थ अस्यायं बलायं महाविनायक ପୂଜାର୍ଚ୍ଚନାଦौ ଜଳଯାତ୍ରା ସଂକଳ୍ପ ମହାକରି ସେ କୁର୍ବିୟ। ତାପରେ ରଖ। अस्मिन् संकल्पित कर्मणि सिद्धन्मे मनसैव संकल्पमस्त्यक्षतपके नमस्कार कर। कलास शिखरे रम्ये शङ्करस्य हिमालये देवता तत्र मुदन्ति। गोटे दिଅ।